अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यञ्च भूतानामन्त एव च। अहम आत्मा गुडाकेश सर्वभूत आशय स्थितः अहम आदिः च मध्यम च भूतानां अन्तः एव च। अहमात्मा गुडाकेश अहमात्मा गुडाकेश सर्वभूताशयस्थितः सर्वभूताशयस्थितः अहमादिश्च मध्यञ्च अहमादिश्च मध्यञ्च भूतानामन्त एव च। भूतानामन्त एव च। अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यञ्च भूतानामन्त एव च। अहमादिश्च मध्यञ्च भूतानामन्त एव च। अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यञ्च भूतानामन्त एव च। अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यञ्च भूतानामन्त एव च।